अंगं हरेः पुलकभूषणमाश्रयन् ते भृङ्गाङ्गणेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धामुहुः विदधति वदने मुरारेः प्रेमत्र प्रणिहितानि गतगतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय सा मे श्रियं दिशतु सागरसम्भवाय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिमे मणङ्गतन्त्रम् आकेकरस्थित कणिनिकपक्ष्मनेत्रम् भूत्यै भवेन् मम भुजङ्गसयाङ्गनाय बाह्वन्तरे मधुजितश्रुतकौस्तुभे हारावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावगतु मे कमलालयाय कालाम्बुदालि ललितोरसि कैटबारे दारादरे स्फुरतिय तडितङ्गणे मातु समस्त जगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमत खलु यत्प्रभावा माङ्गल्यबाजी मधुमातिनी मन्मथेन मय्यापते तदिग मन्तरमीक्षणादं मन्दालसं च मकरालय कन्यकाय विश्वामरेन्द्र पदविप्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदधु मयि क्षणार्थम् इन्दीवरोदर सगोदरम् इंदिराय इष्टाविशिष्टमतयोऽपि यया दयाद्रा दृष्ट्या द्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रकृष्टकमलोदर पुष्टिं कृषीट मम पुष्कर विठराय ध्याधयानुपवनो द्रविणाबुधाराम् अस्मिन् किञ्चन विहङ्गसीसौ विषण्णे
दुष्कर्मधन्म मपणीय चिराय दूरं नारायण प्रणयिनी नयनाभुवका गीदेवदेदी गरुडध्वज सुन्दरीति सा कंबरीति शशिशेखर वल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थिताय तस्यै नमस्त्रभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवाय शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तम वल्लभायै नमोऽस्तु नालिक निवारणायै नमोऽस्तु दुग्धादधि जन्मभूम्यै नमोऽस्तु सोमामृत सोदरायै नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयपरायै नमोऽस्तु सार्गायुध वल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु मूर्त्यै भुवन प्रसूत्यै नमोऽस्तु देवादिभिः अर्चितायै नमोऽस्तु नन्दात्मज वल्लभायै संपत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदान विभवानि सरोरुहाक्षी त्वद्वल्दनानि दुरितकरणोद्यतानि मामेव मातरणिसं कलयन्तो मान्ये यत्कटाक्षसमुपासना विधिः सेवकस्य सकलात् सम्पदः सन्तनोति वचनाङ्ग मानसैः त्वामुरारे हृदये स्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्गस्तिभिः कनककुम्भमुखपसृष्ट स्वर्वाहिनी
विमलचारु जलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकादिनाथ गृहिणीम् अमृताप्तिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमम् दयाया स्तुवन्ति ये स्तुतिभिरमि बिरन्वगम् त्रयीमयीं त्रिभुवन मातरं रमां गुणाधिका गुरुतर भाग्यभागिनः भवन्ति ते भुवि बुधभाविताशया भवन्ति ते भुवि बुधभाविताशया